अथ ऋग्वेदोक्तम् श्रेयोक्तम् अथ सङ्कल्पः देशकालौ संकृत्य मम सकुटुम्बस्य सपरिवारस्य नित्य कल्याणप्राप्त्यर्थम् लक्ष्मी निवासपूर्वक मनोऽभिलाषित विपुल लक्ष्मी प्राप्त्यर्थम् सर्वदा मम गृहे लक्ष्मी निवासार्थम् च श्री महालक्ष्मी देव्याः प्रीत्यर्थम् श्रेयोक्तस्य पाठमहम् करिष्ये। ॐ हिरण्यवर्णाम् हरिणीम् सुवर्णरजतस्रजाम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो म आवह ताम् म आवह जातवेदो लक्ष्मीमनपगामिनीम् यस्याम् हिरण्यम् विन्देयम् गामस्वम् पुरुषानहम् अश्वपूर्वाम् रथमध्याम् हस्तिनादप्रमोदिनीम् श्रियम् देवीमुपहव्ये शर्मा देवी जुषताम् काम् सोऽस्मिताम् हिरण्यप्राकार मार्द्राम् ज्वलन्तीम् तृप्ताम् तर्पयन्तीम् पद्मे स्थिताम् पद्मवर्णाम् तामिहोपवये श्रियाम् चन्द्राम् प्रभासाम् यशसा ज्वलन्तीम् श्रियम् लोके देवजुष्टामुदाराम् ताम् पद्मिनीमिम् शरणम् प्रपद्ये अलक्ष्मीर्मेणस्यताम् त्वाम् वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु माम् देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिम् ददातु मे क्षुतपिपासामलाम् ज्येष्ठाम् लक्ष्मीम् नाशयाम्यहम् अभूतिमसमृद्धिम् च सर्वाम् निरनुद मे गृहात् गन्धद्वाराम् दुराधर्षाम् नित्यपुष्टाम् करीषिणीम् ईश्वरीम् सर्वभूतानाम् तामिहोपवये श्रियाम् मनसः काममाकूतिम् वाचः सत्यमसीमहि पशूनाम् रूपमन्नस्य मयि श्रीश्रयताम् यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दम श्रियम् वासय मे कुले मातरम् पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिक्लेत् मे गृहे निच देवीम् मातरम् श्रियम् वासय मे कुले आर्द्राम् पुष्करणीम् पुष्टिम् पिङ्गलाम् पद्ममालिनीम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो म आवह आर्द्राम् यः करणीम् जष्टिम् सुवर्णाम् हेममालिनीम् शौर्याम् हिरण्मयीम् लक्ष्मीम् जातवेदो म आवह ताम् ममावह जातवेदो लक्ष्मीमनपगामिनीम् यस्याम् हिरण्यम् प्रभूतम् गावो दास्योऽस्त्वान् विन्देयम् पुरुषानहम् यः शुचिः प्रयतो भूत्वा जुह्यादाज्यमन्वः सूक्तम् पञ्चदशर्षम् च श्रीकामः सततम् जपेत् महालक्ष्मी च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् इति श्रीसूक्तम् सम्पूर्णम्। अथ ऋग्वेदोक्तम् श्रेयोक्तम् अथ सङ्कल्पः देशकालौ संकृत्य मम सकुटुम्बस्य सपरिवारस्य नित्य कल्याणप्राप्त्यर्थम् लक्ष्मी निवासपूर्वक मनोऽभिलाषित विपुल लक्ष्मी प्राप्त्यर्थम् सर्वदा मम गृहे लक्ष्मी निवासार्थम् च श्री महालक्ष्मी देव्याः प्रीत्यर्थम् श्रेयोक्तस्य पाठमहम् करिष्ये। ॐ हिरण्यवर्णाम् हरिणीम् सुवर्णरजतस्रजाम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो म आवह ताम् म आवह जातवेदो लक्ष्मीमनपगामिनीम् यस्याम् हिरण्यम् विन्देयम् गामस्वम् पुरुषानहम् अश्वपूर्वाम् रथमध्याम् हस्तिनादप्रमोदिनीम्
श्रियम् देवीमुपहव्ये शर्मा देवी जुषताम् काम् सोऽस्मिताम् हिरण्यप्राकार मार्द्राम् ज्वलन्तीम् तृप्ताम् तर्पयन्ते पद्मे स्थिताम् पद्मवर्णाम् तामिहोपवये श्रियाम् चन्द्राम् प्रभासाम् यशसा ज्वलन्तीम् श्रियम् लोके देवजुष्टामुदाराम् ताम् पद्मिनीमिम् शरणम् प्रपद्ये अलक्ष्मीर्मेणस्यताम् त्वाम् वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु माम् देवसखः कीर्तिश्यमणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिम् ददातु मे क्षतपिपासामलाम् ज्येष्ठाम् लक्ष्मीम् नाशयाम्यहम् अभूतिमसमृद्धिम् च सर्वाम् निरनुद मे गृहात् गन्धद्वाराम् दुराधर्षाम् नित्यपुष्टाम् करीषिणीम् ईश्वरीम् सर्वभूतानाम् तामिहोपवये श्रियाम् मनसः काममाकूतिम् वाचः सत्यमसीमहि पशूनाम् रूपमन्नस्य मयि श्रीश्रयताम् यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दम श्रियम् वासय मे कुले मातरम् पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिक्लेत् मे गृहे निच देवीम् मातरम् श्रियम् वासय मे कुले आर्द्राम् पुष्करणीम् पुष्टिम् पिङ्गलाम् पद्ममालिनीम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो म आवह आर्द्राम् यः करणीम् जष्टिम् सुवर्णाम् हेममालिनीम् शौर्याम् हिरण्मयीम् लक्ष्मीम् जातवेदो म आवह ताम् ममावह जातवेदो लक्ष्मीमनपगामिनीम् यस्याम् हिरण्यम् प्रभूतम् गावो दास्योऽस्त्वान् विन्देयम् पुरुषानहम् यः शुचिः प्रयतो भूत्वा जुह्यादाज्यमन्वः सूक्तम् पञ्चदशर्षम् च श्रीकामः सततम् जपेत् महालक्ष्मी च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् इति श्रीसूक्तम् सम्पूर्णम्। अथ ऋग्वेदोक्तम् श्रीसूक्तम् अथ सङ्कल्पः देशकालौ संकृत्य मम सकुटुम्बस्य सपरिवारस्य नित्य कल्याणप्राप्त्यर्थम् लक्ष्मीनिवासपूर्वक मनोऽभिलाषित विपुल लक्ष्मी प्राप्त्यर्थम् सर्वदा मम गृहे लक्ष्मीनिवासार्थम् च श्रीमहालक्ष्मी देव्याः प्रीत्यर्थम् श्रीसूक्तस्य पाठमहम् करिष्ये। ॐ हिरण्यवर्णाम् हरिणीम् सुवर्णरजतस्रजाम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो म आवह ताम् म आवह जातवेदो लक्ष्मीमनपगामिनीम् यस्याम् हिरण्यम् विन्देयम् गामस्वम् पुरुषानहम् अश्वपूर्वाम् रथमध्याम् हस्तिनादप्रमोदिनीम् श्रियम् देवीमुपहव्ये शर्मा देवी जुषताम् काम् सोऽस्मिताम् हिरण्यप्राकार मार्द्राम् ज्वलन्तीम् तृप्ताम् तर्पयन्ते पद्मे स्थिताम् पद्मवर्णाम् तामिहोपवये श्रियाम् चन्द्राम् प्रभासाम् यशसा ज्वलन्तीम् श्रियम् लोके देवजुष्टामुदाराम् ताम् पद्मिनीमिम् शरणम् प्रपद्ये अलक्ष्मीर्मेणस्यताम् त्वाम् वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु माम् देवसखः कीर्तिश्यमणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिम् ददातु मे क्षतपिपासामलाम् ज्येष्ठाम् लक्ष्मीम् नाशयाम्यहम्
अभोतिमसमृद्धिम् च सर्वाम् निडनुद मे गृहात् गन्धद्वाराम् दुराधर्षाम् नित्यपुष्टाम् करीषिणीम् ईश्वरीम् सर्वभूतानाम् तामिहोपव्यये श्रियाम् मनसः काममाकूतिम् वाचः सत्यमसीमहि पशूनाम् रूपमन्नस्य मयि श्रीश्रयताम् यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियम् वासय मे कुले मातरम् पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिक्लेत् मे गृहे निच देवीम् मातरम् श्रियम् वासय मे कुले आर्द्राम् पुष्करणीम् पुष्टिम् पिङ्गलाम् पद्ममालिनीम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो म आवह आर्द्राम् यः करणीम् जष्टिम् सुवर्णाम् हेममालिनीम् शौर्याम् हिरण्मयीम् लक्ष्मीम् जातवेदो म आवह ताम् ममावह जातवेदो लक्ष्मीमनपगामिनीम् यस्याम् हिरण्यम् प्रभूतम् गावो दास्योऽस्त्वान् बिन्देयम् पुरुषानहम् यः शुचिः प्रयतो भूत्वा जुह्यादाज्यमन्वः सूक्तम् पञ्चदशर्षम् च श्रीकामः सततम् जपेत् महालक्ष्मी च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् इति श्रीसूक्तम् सम्पूर्णम्। अथ ऋग्वेदोक्तम् श्रीसूक्तम् अथ सङ्कल्पः देशकालौ सङ्कृत्य मम सकुटुम्बस्य सपरिवारस्य नित्य कल्याणप्राप्त्यर्थम् लक्ष्मीनिवासपूर्वक मनोऽभिलाषित विपुल लक्ष्मी प्राप्त्यर्थम् सर्वदा मम गृहे लक्ष्मीनिवासार्थम् च श्रीमहालक्ष्मी देव्याः प्रीत्यर्थम् श्रीसूक्तस्य पाठमहम् करिष्ये। ॐ हिरण्यवर्णाम् हरिणीम् सुवर्णरजतस्रजाम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो म आवह ताम् म आवह जातवेदो लक्ष्मीमनपगामिनीम् यस्याम् हिरण्यम् बिन्देयम् गामस्वम् पुरुषानहम् अश्वपूर्वाम् रथमध्याम् हस्तिनादप्रमोदिनीम् श्रियम् देवीमुपहव्ये शर्मा देवी जुषताम् काम् सोऽस्मिताम् हिरण्यप्राकार मार्द्राम् ज्वलन्तीम् तृप्ताम् तर्पयन्तीम् पद्मे स्थिताम् पद्मवर्णाम् तामिहोपव्यये श्रियाम् चन्द्राम् प्रभासाम् यशसा ज्वलन्तीम् श्रियम् लोके देवजुष्टामुदाराम् ताम् पद्मिनीमिम् शरणम् प्रपद्ये अलक्ष्मीर्मे नश्यताम् त्वाम् वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु माम् देवसखः कीर्तिश्च सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिम् ददातु मे क्षतपिपासामलाम् ज्येष्ठाम् लक्ष्मीम् नाशयाम्यहम् अभोतिमसमृद्धिम् च सर्वाम् निडनुद मे गृहात् गन्धद्वाराम् दुराधर्षाम् नित्यपुष्टाम् करीषिणीम् ईश्वरीम् सर्वभूतानाम् तामिहोपव्यये श्रियाम् मनसः काममाकूतिम् वाचः सत्यमसीमहि पशूनाम् रूपमन्नस्य मयि श्रीश्रयताम् यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियम् वासय मे कुले मातरम् पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिक्लेत् मे गृहे निच देवीम् मातरम् श्रियम् वासय मे कुले आर्द्राम् पुष्करणीम् पुष्टिम् पिङ्गलाम् पद्ममालिनीम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो म आवह आर्द्राम् यः करणीम् जष्टिम् सुवर्णाम् हेममालिनीम्
शौर्याम् हिरण्मयीम् लक्ष्मीम् जातवेदो म आवह ताम् ममावह जातवेदो लक्ष्मीमनपगामिनीम् यस्याम् हिरण्यम् प्रभूतम् गावो दास्योऽस्त्वान् बिन्देयम् पुरुषानहम् यः शुचिः प्रयतो भूत्वा जुह्यादाज्यमन्वः सूक्तम् पञ्चदशर्षम् च श्रीकामः सततम् जपेत् महालक्ष्मी च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् इति श्रीसूक्तम् सम्पूर्णम्। अथ ऋग्वेदोक्तम् श्रेयसोक्तम् अथ सङ्कल्पः देशकालौ संकृत्य मम सकुटुम्बस्य सपरिवारस्य नित्य कल्याणप्राप्त्यर्थम् लक्ष्मीनिवासपूर्वक मनोऽभिलाषित विपुल लक्ष्मी प्राप्त्यर्थम् सर्वदा मम गृहे लक्ष्मीनिवासार्थम् च श्रीमहालक्ष्मी देव्याः प्रीत्यर्थम् श्रेयसूक्तस्य पाठमहम् करिष्ये। ॐ हिरण्यवर्णाम् हरिणीम् सुवर्णरजतस्रजाम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो म आवह ताम् म आवह जातवेदो लक्ष्मीमनपगामिनीम् यस्याम् हिरण्यम् बिन्देयम् गामस्वम् पुरुषानहम् अश्वपूर्वाम् रथमध्याम् हस्तिनादप्रमोदिनीम् श्रियम् देवीमुपहव्ये शर्मा देवी जुषताम् काम् सोऽस्मिताम् हिरण्यप्राकार मार्द्राम् ज्वलन्तीम् तृप्ताम् तर्पयन्ते पद्मे स्थिताम् पद्मवर्णाम् तामिहोपवये श्रियाम् चन्द्राम् प्रभासाम् यशसा ज्वलन्तीम् श्रियम् लोके देवजुष्टामुदाराम् ताम् पद्मिनीमिम् शरणम् प्रपद्ये अलक्ष्मीर्मेणस्यताम् त्वाम् वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु माम् देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिम् ददातु मे क्षुतपिपासामलाम् ज्येष्ठाम् लक्ष्मीम् नाशयाम्यहम् अभूतिमसमृद्धिम् च सर्वाम् निरनुद मे गृहात् गन्धद्वाराम् दुराधर्षाम् नित्यपुष्टाम् करीषिणीम् ईश्वरीम् सर्वभूतानाम् तामिहोपवये श्रियाम् मनसः काममाकूतिम् वाचः सत्यमसीमहि पशूनाम् रूपमन्नस्य मयि श्रीश्रयताम् यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दम श्रियम् वासय मे कुले मातरम् पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिक्लेत् मे गृहे निच देवीम् मातरम् श्रियम् वासय मे कुले आर्द्राम् पुष्करिणीम् पुष्टिम् पिङ्गलाम् पद्ममालिनीम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो म आवह आर्द्राम् यः करणीम् जष्टिम् सुवर्णाम् हेममालिनीम् शौर्याम् हिरण्मयीम् लक्ष्मीम् जातवेदो म आवह ताम् ममावह जातवेदो लक्ष्मीमनपगामिनीम् यस्याम् हिरण्यम् प्रभूतम् गावो दास्योऽस्त्वान् बिन्देयम् पुरुषानहम् यः शुचिः प्रयतो भूत्वा जुह्यादाज्यमन्वः सूक्तम् पञ्चदशर्षम् च श्रीकामः सततम् जपेत् महालक्ष्मी च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् इति श्रीसूक्तम् सम्पूर्णम्। अथ ऋग्वेदोक्तम् श्रेयसोक्तम् अथ सङ्कल्पः देशकालौ संकृत्य मम सकुटुम्बस्य सपरिवारस्य नित्य कल्याणप्राप्त्यर्थम् लक्ष्मीनिवासपूर्वक मनोऽभिलाषित विपुल लक्ष्मी प्राप्त्यर्थम्
सर्वदा मम गृहे लक्ष्मीनिवासार्थम् च श्रीमहालक्ष्मीदेव्याः प्रीत्यर्थम् श्रीसूक्तस्य पाठमहम् करिष्ये। ॐ हिरण्यवर्णाम् हरिणीम् सुवर्णरजतस्रजाम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो म आवह ताम् म आवह जातवेदो लक्ष्मीमनपगामिनीम् यस्याम् हिरण्यम् विन्देयम् गामस्वम् पुरुषानहम् अश्वपूर्वाम् रथमध्याम् हस्तिनादप्रमोदिनीम् श्रियम् देवीमुपहव्ये शर्मा देवी जुषताम् कांसोऽस्मिताम् हिरण्यप्राकार मार्द्राम् ज्वलन्तीम् तृप्ताम् तर्पयन्ते पद्मे स्थिताम् पद्मवर्णाम् तामिहोपव्ये श्रियाम् चन्द्राम् प्रभासाम् यशसा ज्वलन्तीम् श्रियम् लोके देवजुष्टामुदाराम् ताम् पद्मिनीमिम् शरणम् प्रपद्ये अलक्ष्मीर्मेणस्यताम् त्वाम् वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु माम् देवसखः कीर्तिश्यमणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिम् ददातु मे क्षतपिपासामलाम् ज्येष्ठाम् लक्ष्मीम् नाशयाम्यहम् अभोतिमसमृद्धिम् च सर्वाम् निरनुद मे गृहात् गन्धद्वाराम् दुराधर्षाम् नित्यपुष्टाम् करीषिणीम् ईश्वरीम् सर्वभूतानाम् तामिहोपव्ये श्रियाम् मनसः काममाकूतिम् वाचः सत्यमसीमहि पशूनाम् रूपमन्नस्य मयि श्रीश्रयताम् यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दम श्रियम् वासय मे कुले मातरम् पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिक्लेत् मे गृहे निच देवीम् मातरम् श्रियम् वासय मे कुले आर्द्राम् पुष्करिणीम् पुष्टिम् पिङ्गलाम् पद्ममालिनीम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो म आवह आर्द्राम् यः करणीम् जष्टिम् सुवर्णाम् हेममालिनीम् शौर्याम् हिरण्मयीम् लक्ष्मीम् जातवेदो म आवह ताम् ममावह जातवेदो लक्ष्मीमनपगामिनीम् यस्याम् हिरण्यम् प्रभूतम् गावो दास्योऽस्त्वान् विन्देयम् पुरुषानहम् यः शुचिः प्रयतो भूत्वा जुह्यादाज्यमन्वः सूक्तम् पञ्चदशर्षम् च श्रीकामः सततम् जपेत् महालक्ष्मी च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् इति श्रीसूक्तम् सम्पूर्णम्। अथ ऋग्वेदोक्तम् श्रीसूक्तम् अथ सङ्कल्पः देशकालौ संकृत्य मम सकुटुम्बस्य सपरिवारस्य नित्य कल्याणप्राप्त्यर्थम् लक्ष्मीनिवासपूर्वक मनोऽभिलाषित विपुल लक्ष्मी प्राप्त्यर्थम् सर्वदा मम गृहे लक्ष्मीनिवासार्थम् च श्रीमहालक्ष्मीदेव्याः प्रीत्यर्थम् श्रीसूक्तस्य पाठमहम् करिष्ये। ॐ हिरण्यवर्णाम् हरिणीम् सुवर्णरजतस्रजाम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो म आवह ताम् म आवह जातवेदो लक्ष्मीमनपगामिनीम् यस्याम् हिरण्यम् विन्देयम् गामस्वम् पुरुषानहम् अश्वपूर्वाम् रथमध्याम् हस्तिनादप्रमोदिनीम् श्रियम् देवीमुपहव्ये शर्मा देवी जुषताम् कांसोऽस्मिताम् हिरण्यप्राकार मार्द्राम् ज्वलन्तीम् तृप्ताम् तर्पयन्ते पद्मे स्थिताम् पद्मवर्णाम् तामिहोपव्ये श्रियाम् चन्द्राम् प्रभासाम् यशसा ज्वलन्तीम्
श्रियम् लोके देवजुष्टामुदाराम् ताम् पद्मिनीमिम् शरणम् प्रपद्ये अलक्ष्मीर्मेणस्यताम् त्वाम् वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु माम् देवसखः कीर्तिश्यमणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिम् ददातु मे क्षतपिपासामलाम् ज्येष्ठाम् लक्ष्मीम् नाशयाम्यहम् अभोतिमसमृद्धिम् च सर्वाम् निरनुद मे गृहात् गन्धद्वाराम् दुराधर्षाम् नित्यपुष्टाम् करीषिणीम् ईश्वरीम् सर्वभूतानाम् तामिहोपव्यये श्रियाम् मनसः काममाकूतिम् वाचः सत्यमसीमहि पशूनाम् रूपमन्नस्य मयि श्रीश्रयताम् यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दमा श्रियम् वासय मे कुले मातरम् पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिक्लेत् मे गृहे निच देवीम् मातरम् श्रियम् वासय मे कुले आर्द्राम् पुष्करणीम् पुष्टिम् पिङ्गलाम् पद्ममालिनीम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो म आवह आर्द्राम् यः करणीम् जष्टिम् सुवर्णाम् हेममालिनीम् शौर्याम् हिरण्मयीम् लक्ष्मीम् जातवेदो म आवह ताम् ममावह जातवेदो लक्ष्मीमनपगामिनीम् यस्याम् हिरण्यम् प्रभूतम् गावो दास्योऽस्त्वान् बिन्देयम् पुरुषानहम् यः शुचिः प्रयतो भूत्वा जुह्यादाज्यमन्वः सूक्तम् पञ्चदशर्षम् च श्रीकामः सततम् जपेत् महालक्ष्मी च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् इति श्रीसूक्तम् सम्पूर्णम्। अथ ऋग्वेदोक्तम् श्रीसूक्तम् अथ सङ्कल्पः देशकालौ संकृत्य मम सकुटुम्बस्य सपरिवारस्य नित्य कल्याणप्राप्त्यर्थम् लक्ष्मीनिवासपूर्वक मनोऽभिलाषित विपुल लक्ष्मी प्राप्त्यर्थम् सर्वदा मम गृहे लक्ष्मीनिवासार्थम् च श्रीमहालक्ष्मी देव्याः प्रीत्यर्थम् श्रीसूक्तस्य पाठमहम् करिष्ये। ॐ हिरण्यवर्णाम् हरिणीम् सुवर्णरजतस्रजाम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो म आवह ताम् म आवह जातवेदो लक्ष्मीमनपगामिनीम् यस्याम् हिरण्यम् बिन्देयम् गामस्वम् पुरुषानहम् अश्वपूर्वाम् रथमध्याम् हस्तिनादप्रमोदिनीम् श्रियम् देवीमुपहव्ये शर्मा देवी जुषताम् काम् सोऽस्मिताम् हिरण्यप्राकार मार्द्राम् ज्वलन्तीम् तृप्ताम् तर्पयन्तीम् पद्मे स्थिताम् पद्मवर्णाम् तामिहोपव्यये श्रियाम् चन्द्राम् प्रभासाम् यशसा ज्वलन्तीम् श्रियम् लोके देवजुष्टामुदाराम् ताम् पद्मिनीमिम् शरणम् प्रपद्ये अलक्ष्मीर्मेणस्यताम् त्वाम् वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु माम् देवसखः कीर्तिश्यमणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिम् ददातु मे क्षतपिपासामलाम् ज्येष्ठाम् लक्ष्मीम् नाशयाम्यहम् अभोतिमसमृद्धिम् च सर्वाम् निरनुद मे गृहात् गन्धद्वाराम् दुराधर्षाम् नित्यपुष्टाम् करीषिणीम् ईश्वरीम् सर्वभूतानाम् तामिहोपव्यये श्रियाम् मनसः काममाकूतिम् वाचः सत्यमसीमहि पशूनाम् रूपमन्नस्य
मयि श्रीश्रयताम् यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियम् वासय मे कुले मातरम् पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिक्लेत् मे गृहे निच देवीम् मातरम् श्रियम् वासय मे कुले आर्द्राम् पुष्करणीम् पुष्टिम् पिङ्गलाम् पद्ममालिनीम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो म आवह आर्द्राम् यः करणीम् जष्टिम् सुवर्णाम् हेममालिनीम् शौर्याम् हिरण्मयीम् लक्ष्मीम् जातवेदो म आवह ताम् ममावह जातवेदो लक्ष्मीमनपगामिनीम् यस्याम् हिरण्यम् प्रभूतम् गावो दास्योऽस्त्वान् विन्देयम् पुरुषानहम् यः शुचिः प्रयतो भूत्वा जुह्यादाज्यमन्वः सूक्तम् पञ्चदशर्षम् च श्रीकामः सततम् जपेत् महालक्ष्मी च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् इति श्रीसूक्तम् सम्पूर्णम्। अथ ऋग्वेदोक्तम् श्रीसूक्तम् अथ सङ्कल्पः देशकालौ सङ्कृत्य मम सकुटुम्बस्य सपरिवारस्य नित्य कल्याणप्राप्त्यर्थम् लक्ष्मीनिवासपूर्वक मनोऽभिलाषित विपुल लक्ष्मी प्राप्त्यर्थम् सर्वदा मम गृहे लक्ष्मीनिवासार्थम् च श्रीमहालक्ष्मी देव्याः प्रीत्यर्थम् श्रीसूक्तस्य पाठमहम् करिष्ये। ॐ हिरण्यवर्णाम् हरिणीम् सुवर्णरजतस्रजाम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो म आवह ताम् म आवह जातवेदो लक्ष्मीमनपगामिनीम् यस्याम् हिरण्यम् विन्देयम् गामस्वम् पुरुषानहम् अश्वपूर्वाम् रथमध्याम् हस्तिनादप्रमोदिनीम् श्रियम् देवीमुपहव्ये शर्मा देवी जुषताम् काम् सोऽस्मिताम् हिरण्यप्राकार मार्द्राम् ज्वलन्तीम् तृप्ताम् तर्पयन्ते पद्मे स्थिताम् पद्मवर्णाम् तामिहोपव्ये श्रियाम् चन्द्राम् प्रभासाम् यशसा ज्वलन्तीम् श्रियम् लोके देवजुष्टामुदाराम् ताम् पद्मिनीमिम् शरणम् प्रपद्ये अलक्ष्मीर्मे नश्यताम् त्वाम् वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु माम् देवसखः कीर्तिश्च सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिम् ददातु मे क्षुतपिपासामलाम् ज्येष्ठाम् लक्ष्मीम् नाशयाम्यहम् अभोतिमसमृद्धिम् च सर्वाम् निरनुद मे गृहात् गन्धद्वाराम् दुराधर्षाम् नित्यपुष्टाम् करीषिणीम् ईश्वरीम् सर्वभूतानाम् तामिहोपव्ये श्रियाम् मनसः काममाकूतिम् वाचः सत्यमसीमहि पशूनाम् रूपमन्नस्य मयि श्रीश्रयताम् यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियम् वासय मे कुले मातरम् पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिक्लेत् मे गृहे निच देवीम् मातरम् श्रियम् वासय मे कुले आर्द्राम् पुष्करणीम् पुष्टिम् पिङ्गलाम् पद्ममालिनीम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो म आवह आर्द्राम् यः करणीम् जष्टिम् सुवर्णाम् हेममालिनीम् शौर्याम् हिरण्मयीम् लक्ष्मीम् जातवेदो म आवह ताम् ममावह जातवेदो लक्ष्मीमनपगामिनीम् यस्याम् हिरण्यम् प्रभूतम् गावो दास्योऽस्त्वान् विन्देयम् पुरुषानहम् यः शुचिः प्रयतो भूत्वा जुह्यादाज्यमन्वः
सूक्तम् पञ्चदशर्षम् च श्रीकामः सततम् जपेत् महालक्ष्मी च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् इति श्रीसूक्तम् सम्पूर्णम्। अथ ऋग्वेदोक्तम् श्रीसूक्तम् अथ सङ्कल्पः देशकालौ संकृत्य मम सकुटुम्बस्य सपरिवारस्य नित्य कल्याण प्राप्त्यर्थम् लक्ष्मी निवासपूर्वक मनोऽभिलाषित विपुल लक्ष्मी प्राप्त्यर्थम् सर्वदा मम गृहे लक्ष्मी निवासार्थम् च श्री महालक्ष्मी देव्याः प्रीत्यर्थम् श्री सूक्तस्य पाठमहम् करिष्ये। ॐ हिरण्यवर्णाम् हरिणीम् सुवर्णरजतस्रजाम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो म आवह ताम् म आवह जातवेदो लक्ष्मीमनपगामिनीम् यस्याम् हिरण्यम् विन्देयम् गामस्वम् पुरुषानहम् अश्वपूर्वाम् रथमध्याम् हस्तिनादप्रमोदिनीम् श्रियम् देवीमुपहव्ये शर्मा देवी जुषताम् काम् सोऽस्मिताम् हिरण्यप्राकार मार्द्राम् ज्वलन्तीम् तृप्ताम् तर्पयन्ते पद्मे स्थिताम् पद्मवर्णाम् तामिहोपवये श्रियाम् चन्द्राम् प्रभासाम् यशसा ज्वलन्तीम् श्रियम् लोके देवजुष्टामुदाराम् ताम् पद्मिनीमिम् शरणम् प्रपद्ये अलक्ष्मीर्मे नश्यताम् त्वाम् वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु माम् देवसखः कीर्तिश्च सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिम् ददातु मे क्षतपिपासामलाम् ज्येष्ठाम् लक्ष्मीम् नाशयाम्यहम् अभोतिमसमृद्धिम् च सर्वाम् निरनुद मे गृहात् गन्धद्वाराम् दुराधर्षाम् नित्यपुष्टाम् करीषिणीम् ईश्वरीम् सर्वभूतानाम् तामिहोपवये श्रियाम् मनसः काममाकूतिम् वाचः सत्यमसीमहि पशूनाम् रूपमन्नस्य मयि श्रीश्रयताम् यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दम श्रियम् वासय मे कुले मातरम् पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिक्लेत् मे गृहे निच देवीम् मातरम् श्रियम् वासय मे कुले आर्द्राम् पुष्करिणीम् पुष्टिम् पिङ्गलाम् पद्ममालिनीम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो म आवह आर्द्राम् यः करणीम् जष्टिम् सुवर्णाम् हेममालिनीम् शौर्याम् हिरण्मयीम् लक्ष्मीम् जातवेदो म आवह ताम् ममावह जातवेदो लक्ष्मीमनपगामिनीम् यस्याम् हिरण्यम् प्रभूतम् गावो दास्योऽस्त्वान् विन्देयम् पुरुषानहम् यः शुचिः प्रयतो भूत्वा जुह्यादाज्यमन्वः सूक्तम् पञ्चदशर्षम् च श्रीकामः सततम् जपेत् महालक्ष्मी च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् इति श्रीसूक्तम् सम्पूर्णम्। अथ ऋग्वेदोक्तम् श्रीसूक्तम् अथ सङ्कल्पः देशकालौ संकृत्य मम सकुटुम्बस्य सपरिवारस्य नित्य कल्याण प्राप्त्यर्थम् लक्ष्मी निवासपूर्वक मनोऽभिलाषित विपुल लक्ष्मी प्राप्त्यर्थम् सर्वदा मम गृहे लक्ष्मी निवासार्थम् च श्री महालक्ष्मी देव्याः प्रीत्यर्थम् श्री सूक्तस्य पाठमहम् करिष्ये। ॐ हिरण्यवर्णाम् हरिणीम् सुवर्णरजतस्रजाम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो म आवह
ताम् आवह जातवेदो लक्ष्मीमनपगामिनीम् यस्याम् हिरण्यम् विन्देयम् गामस्वम् पुरुषानहम् अश्वपूर्वाम् रथमध्याम् हस्तिनादप्रमोदिनीम् श्रियम् देवीमुपहव्ये शर्मा देवी जुषताम् कांसोऽस्मिताम् हिरण्यप्राकारा मार्द्राम् ज्वलन्तीम् तृप्ताम् तर्पयन्ते पद्मे स्थिताम् पद्मवर्णाम् तामिहोपवये श्रियाम् चन्द्राम् प्रभासाम् यशसा ज्वलन्तीम् श्रियम् लोके देवजुष्टामुदाराम् ताम् पद्मिनीमिम् शरणम् प्रपद्ये अलक्ष्मीर्मेणस्यताम् त्वाम् वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतुमाम् देवसखः कीर्तिश्यमणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिम् ददातु मे क्षुतपिपासामलाम् ज्येष्ठाम् लक्ष्मीम् नाशयाम्यहम् अभोतिमसमृद्धिम् च सर्वाम् निरनुद मे गृहात् गन्धद्वाराम् दुराधर्षाम् नित्यपुष्टाम् करीषिणीम् ईश्वरीम् सर्वभूतानाम् तामिहोपवये श्रियाम् मनसः काममाकूतिम् वाचः सत्यमसीमहि पशूनाम् रूपमन्नस्य मयि श्रीश्रयताम् यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियम् वासय मे कुले मातरम् पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिक्लेत् मे गृहे निच देवीम् मातरम् श्रियम् वासय मे कुले आर्द्राम् पुष्करिणीम् पुष्टिम् पिङ्गलाम् पद्ममालिनीम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो म आवह आर्द्राम् यः करणीम् जष्टिम् सुवर्णाम् हेममालिनीम् शौर्याम् हिरण्मयीम् लक्ष्मीम् जातवेदो म आवह ताम् ममावह जातवेदो लक्ष्मीमनपगामिनीम् यस्याम् हिरण्यम् प्रभूतम् गावो दास्योऽस्त्वान् विन्देयम् पुरुषानहम् यः शुचिः प्रयतो भूत्वा जुह्यादाज्यमन्वः सूक्तम् पञ्चदशर्षम् च श्रीकामः सततम् जपेत् महालक्ष्मी च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् इति श्रीसूक्तम् सम्पूर्णम्।